ఉన్నారు కాబట్టి ఆయనంత త్వరగా మీరు పూర్తి చేసుకోండి. सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वन्नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरकं शाश्वतं शुभमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्यानाध्यानं नारायणः परः किञ्चित् जगत् सर्वं दृश्यते अन्तर्बहिष्यतः सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कपिलं समुद्रेन्दं विश्वशम्भुं पद्मकोशप्रदेकाशकं हृदयं चाप्यथोमुखम् अधो निश्यामितस्यान्ते नाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महतो सन्ततकं शिलापिस्तुलं मध्याकोशसन्निभम् तस्यान्ते सुशिरं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानद्यर्विश्वाद्यर्विश्वतोमुखः स्तोत्रभुग्विभजन्तिष्ठन्नाहारमदनकविः तिर्यगोर्धमदश्यायेरस्वयस्तस्य सन्तः सन्तापयकृस्तं देहमापादतलमस्तकः तस्य मध्ये मन्निशिखाणीयोऽध्वायवस्थितः नीलतो यतमध्यस्थात् विद्युल्लेखेव भास्वरः सत्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्वमाम् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतनमनाय नमो मनोन्मनाय नमः अघोरेभ्यो अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यवदये विद्यावदय उमापतये पशुपतये नमो नमः। उदगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः। सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्रस्तन्नो नमो नमः। विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वोऽप्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तद्रुद्राय प्रदेकसे निर्गतमाय विकृते भोजे मशब्दमगं भुजे सर्वोऽप्येष रुद्रस्तस्मै रुद्राय नमो अस्तु। ओम हर हर नमः सोमाय रुद्राय नमः आर्याय दारुणाय नमः शिवाय नमः शुभदये नमः उग्राय भीमाय नमः अग्रे वदाय दूरे वदाय नमः हन्त्रे दहनीयते नमः वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः शम्भवे नमः नमः शङ्कराय नमः स्कराय नमः शिवाय शिवतराय
शंतमे मयस्तमे प्रियंतमे कामस्तमे कामस्तमे रोमनसस्तमे भद्रंतमे श्रेयस्तमे वत्सस्तमे भगस्तमे द्रविणंतमे यंतातमे धत्तातमे श्रेयस्तमे धृतस्तमे विश्वंतमे महस्तमे संवित्तमे ज्ञात्रंतमे सोस्तमे कुसोस्तमे श्रीरंतमे कृतंतमे कृतंतमे यक्ष्मंतमे रामयस्तमे जीवातुस्तमे दीर्घायुत्वंतमे नमित्रंतमे भयंतमे सुगंधमे शयवंतमे सोषातमे सुधिरंतमे। ओम शांति शांति शांति। జై గురుదత్త. మన మీకందరికీ తెలుసు, క్రితం సంవత్సరం అప్పాజీ గారు కాశీలో అతిరుద్రయాగం చేశారు, రుద్రయాగం చేశారు. ఆ కాశీ విశ్వేశ్వర దేవస్థానమైన ప్రధానార్చకులైన ద్వివేది గారికి మన ఆశ్రమ సెక్రటరీ అయిన కార్యదర్శి అయిన మన మానసదత్త గారు ఆయనకి సన్మానం చేస్తారు. पार्वती काशी विश्वनाथ स्वामी की, सद्गुरु महाराज की जय।